कुबेराय नमः ॐ धनदाय नमः ॐ श्रीमदे नमः ॐ यक्षेशाय नमः ॐ गुह्यकेश्वराय नमः ॐ निधीशाय नमः ओ शङ्करसखाय नमः ॐ महालक्ष्मीनिवासभुवये नमः ओ महापद्मनिधीशाय नमः य नमः पद्मनिधीश्वराय नमः ॐ शङ्काङ्ख्यनिधिनाथाय नमः मकराख्यनिधिप्रियाय नमः सुखचापनिधिनायकाय नमः ॐ मुकुन्दनिधिनायकाय नमः ॐ कुन्दाक्यनिधिनाताय नमः ॐ नीलनित्याधिपाय नमः महते नमः ॐ वरनित्याधिपाय नमः ॐ पूज्याय नमः ॐ लक्ष्मीसाम्राज्यदायकाय नमः ॐ इलपिलापतये नमः धीशाय नमः ओ कुलोधीशाय नमः ओ अश्वरूपाय नमः ओ विश्ववन्द्याय नमः ओ विशेषज्ञानाय नमः ॐ विशारदाय नमः ॐ नळकूभरनाथाय नमः ॐ मणिग्रीवपित्रे नमः ॐ घूडमन्त्राय नमः ॐ वैश्रवणाय नमः ॐ चित्रलेखामनप्रियाय नमः ॐ एकपिङ्काय नमः ॐ अलकाधीशाय नमः ॐ स्त्याय नमः ॐ नरवाहनाय नमः ॐ कैलासशैलनिलयाय नमः ॐ राज्यदाय नमः ॐ रावणाग्रजाय नमः ॐ चित्रचैत्ररथाय नमः ॐ उद्यानविहाराय नमः ॐ सुकुतूहलाय नमः ॐ महोत्साय नमः ॐ महाप्राज्ञाय नमः ॐ पुष्पकवाहनाय नमः ॐ सार्वभौमाय नमः ॐ अङ्गनाथाय नमः ॐ सोमाय नमः ॐ सौम्यदीकेश्वराय नमः ॐ पुण्यात्मने नमः ॐ पुरोहतश्रियै नमः ॐ सर्वपुण्यजनेश्वराय नमः ॐ नित्यकीर्तये नमः ॐ लङ्काप्राक्तननायकाय नमः ॐ यक्षाय नमः ॐ परमशान्तात्मने नमः ॐ यक्षराजे नमः ॐ यक्षिणीविरुक्ताय नमः ॐ किन्नरेश्वराय नमः किं किंपुरुषनाथाय नमः ॐ खड्गायुधाय नमः ॐ वशिने नमः ॐ ईशानदक्षपार्श्वस्थाय नमः ॐ वायुनामसमाश्रयाय नमः धर्ममार्गैकनिरताय नमः ॐ धर्मसम्मुखसंस्थिताय नमः ॐ नित्येश्वराय नमः ॐ धनाध्यक्षाय नमः ॐ अष्टलक्ष्म्याश्रीतालयाय नमः ॐ मनुष्यधर्मण्ये नमः ॐ सकृताय नमः ॐ कोशलक्ष्मीसमाश्रिताय नमः ॐ धनलक्ष्मीनित्यवासाय नमः ॐ धान्यलक्ष्मीनिवासभुवये नमः ॐ अश्वलक्ष्मीसदावासाय नमः ॐ गजलक्ष्मीस्थिरालयाय नमः ॐ राज्यलक्ष्मीजन्मगेहाय नमः ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः ॐ अखण्डैश्वर्यसंयुक्ताय नमः ॐ नित्यानन्दाय नमः ॐ सुखाश्रयाय नमः ॐ नित्यतृप्ताय नमः ॐ निदिवेत्रे नमः ॐ निराशाय नमः ॐ निरुपद्रवाय नमः ॐ नित्यकामाय नमः ॐ निराकाङ्क्षाय नमः निरुपादिकवासभुवये नमः ॐ शान्ताय नमः ॐ सर्वगुणोपेताय नमः ॐ सर्वज्ञाय नमः ॐ सर्वसम्मताय नमः ॐ सर्वाणि करुणापात्राय नमः ॐ सदानन्दकृपालयाय नमः ॐ गन्धर्वकुलसंसेव्याय नमः ॐ सौकन्धिककुसुमप्रियाय नमः ॐ स्वर्णनगरीवासाय नमः ॐ निधिपीठसमाश्रिताय नमः ॐ महामेरुद्रास्ताय ने नमः ॐ महर्षिगणसंस्तुताय नमः ॐ तुष्टाय नमः ॐ शूर्पणखाज्येष्ठाय नमः ॐ शिवपूजारथाय नमः ॐ अनघाय नमः ॐ राजयोगसमायुक्ताय नमः ॐ राजशेखरपूजये नमः ॐ राजराजाय नमः ॐ कुबेराय नमः इति श्रीकुबेर अष्टोत्तरशतनामावळी सम्पूर्णम्